अस्तु महोदय। तत्र यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य तत्र चतुष्पञ्चाशं श्लोकं पठितवन्तः। त्रिपञ्चाशः च एषः पाठः अस्माकं क्रमे प्रवृत्तः आसीत्। तत्र अग्नेः नाम्नां प्रसङ्गः। अग्नेः चतुस्त्रिंशत् नामानि अस्माभिः पठ्यमानानि सन्ति। तत्र बर्हिः शुष्मा कृष्णवर्त्मा शोचिष्केश उषर्बुधः आश्रयाशो बृहद्भानुः कृशानः पावको नलः इति इमानि तत्र नामानि अस्माभिः पठितानि। हा, ततः इतः अग्रिमं श्लोकम् अधुना पठामः। चतुष्पञ्चाशः पाठः अस्माकं क्रमे आरब्धः भवति। पञ्चपञ्चाशं पद्यमध्ये पठनीयम्। लोहिताश्वो वायुसखः शिखावानाशुषुक्षणिः हिरण्यरेता हुतभुक् दहनो हव्यवाहनः। हम्म? इमानि तत्र पठामः क्रमशः। पश्यन्तु तर्हि। तत्र लोहिताश्वः इत्यस्ति खलु। हम्म। तर्हि पश्यन्तु, लोहिताः अश्वाः यस्य किमस्ति किल तत्र अ, लोहितः नाम वर्णविशेषः भवति महोदय। तत्रापि कः वर्णः? रक्तवर्णः। रक्तवर्णस्य तत्र लोहित इति नाम भवति। हम्म। तर्हि अस्य अश्वाः ये सन्ति कस्य? अग्नेः। ते अश्वाः लोहितवर्णीयाः भवन्ति। तेषु यः वर्णः सः लौहवर्णः भवति इति बहुव्रीहिसमासस्य अस्य अर्थः तत्र भवति। सम्यक्। हम्म। ततः लोहित यः इति शब्दः अस्ति तस्यापि व्युत्पत्तिः यद्यपि तत्पर्यायशब्देषु अग्रे पठ्येत पठिष्यते, तथापि एकवारं पश्यामः कथं लोहितशब्दस्य कल्पद्रुमाय व्युत्पत्तिः उक्ता वर्तते। लोहितं, हा, रुह धातुः भवति। तत्र उणादिसूत्रेण इतन् प्रत्ययः भवति। र धातुः रकारस्य लकारः च भवति। गुणादिकं कृत्वा लोहितम् इति तत्र सिद्धं भवति। ततः एकक्षणं केऽपि प्रविशन्ति। अश्वः, अश्वशब्दः तु तत्र अश् धातोः, अशु व्याप्तौ इति धातोः वा क्वन् प्रत्यये कृते सिद्ध्यति। अस्तु तर्हि लोहिताश्वाः, लोहितवर्णीयाः अश्वाः यस्य सन्ति सः लोहिताश्वः भवति इति तत्र स्पष्टता अस्ति एव। अग्रिमः शब्दः कः? हम्म, वायोः सखः, वायुसखः इति अस्ति खलु अग्रिमः शब्दः। वायुसखः अस्य शब्दस्य विषये पश्यामः। वायोः सखा इति षष्ठी तत्पुरुषः अस्ति।
षष्ठी तत्पुरुष परतया अस्य विग्रहः अत्र कृतः वर्तते। परन्तु अत्र समासान्तः प्रत्ययः एकः भवति। सः कः? राजाः सखिभ्यश्टच इत्यनेन सह समासान्तप्रत्ययः क्रियते। एकक्षणं, रजनीशमहोदयः प्रविशति। हम्म। हाँ, राजाः सखिभ्यश्टच इत्यनेन टच प्रत्ययः भवति, तस्य अच् अवशिष्यते। म्यूट् कृतम्। टच प्रत्ययः भवति, टचः अ अवशिष्यते। वायु सखी अ यस्यति च इत्यनेन सखी इत्यत्र इकारस्य लोपः भवति। वायुसख अ वायुसख विभक्तिकार्यं क्रियते चेत् वायुसखः इति रूपं सिद्धं भवति। सम्यक्, वायुसखा इत्यपि प्रयोगः अस्ति। अस्मिन् कः वा सखा वा महोदय? सखः तु पठितः मन्यः, तद् अधुनैव साधितं। वायुसखा, कोशस्य मूले वायुसखः इति अस्ति। एवं खलु? तयोः सखा इति उक्तं, सखी शब्दवत्, सखी शब्दतः एव भवति किल? टच् प्रत्ययं कृत्वा, टच् प्रत्ययं कृत्वा अकारान्तः शब्दः अस्माभिः साधितः अस्ति। साधितः वायुसखः इति। परन्तु वायुसखा इत्यपि भवति, तद्विषये अधुना वदन् अस्मि अहम्। एवं खलु अस्तु। महोदय? अस्तु महोदय। अस्तु, महोदयः वदति। मनोज महोदयस्य कोऽपि प्रश्नः अस्ति, वदतु। आचार्य, एवमेव तर्हि अतिसखः परमसखः इति अकारान्तत्वं साधयितुं शक्नुमः वा टच् प्रत्ययस्य आम्, टच् विधानेन? प्रत्ययेन साध्यते, साध्यते। समासान्तः एषः प्रत्ययः भवति, साध्यते। वायुसखा इत्यपि अस्ति। अस्मिन् पक्षे टजभावात् अनङ्सौ इति अनङ्। तत्र सिद्धान्तकौमुद्यामपि सखिशब्दस्य चर्चा चलति खलु अद्यत्वे। तर्हि तत्र यथा सखा शब्दः सुसखा इति शब्दः साधितः, तद्वत् वायुसखा इत्यपि शब्दः साधयितुं शक्यते। सखी इति शब्दस्य इकारस्य स्थाने अनङादेशं कृत्वा वायुसखन् इति शब्दः भवति, विभक्तिकार्ये कृते वायुसखा इति रूपं सिद्धं भवति इति अस्ति अत्र विशेषः। महोदय, प्रश्नः अस्ति। हम्म। तत्र अष्टाध्याय्यां तु रोहिताश्वः इति लिखितं, लोहिताश्वः वा रोहिताश्वः वा? हा, पाठभेदः भवितुमर्हति। एवं वा? अस्तु। अत्र तु पाठः यः अस्ति, अत्र पश्यतु, उपरि दर्शयामि। अत्र अस्ति, लोहिताश्वो वायुसखः आशुषुक्षणिः हिरण्यरेताहुतभुक्दहनो हव्यवाहनः। अष्टाध्यायी.com मध्ये पश्यति वा भवती? आम् आम्, तस्मिन् तु तत्र श्लोकसङ्ख्या का अस्ति? एकनिमिषं महोदय, दृष्ट्वा वदामि। 66 अस्ति। चतुश्च 66। षट्षष्टि। षट्षष्टि। चतुष्षष्टि, षट्षष्टि। आम्। तत्र भेदः अस्ति, सङ्ख्यायाः भेदः। रोहिताश्वः इति अस्ति तत्र। आम् आम्, रोहिताश्व। लोहितशब्दः अपि भवति, रोहित लोहित अनयोः समानः अर्थः अस्ति। ओ एवं वा? अस्तु। रोहित लोहित अनयोः समानः अर्थः, रक्तम् इत्येव। उभयोः रुह धातुः भवति। तत्र रकार रेफस्य लकारादेशः अपि भवति। लकारादेशपक्षे लोहित इति रूपम्, अन्यथा रोहित इति रूपम् अपि भवति महोदय। तथा पाठः चेत् रोहिताश्वः अपि सिद्ध्यति, अन्यथा लोहिताश्वः इति तु सिद्ध्यति एव खलु, न वा? हा सत्यं, लोहित तु जानीमः, परन्तु रोहित तु नूतनः शब्दः अस्ति। अस्तु। रोहित वा अथवा लोहितः नूतनः? लोहित तु ज्ञास्यामः किल महोदय, हा, लोहितः तु न न रक्तवर्णः अस्ति।
न रोहितशब्दः अपि प्रसिद्धः। अस्तु। अत्र उत्तरभारते बहूनां रोहित इति नामानि अपि भवन्ति। हा, तत्तु अस्ति एव। अस्तु, हा। समीचीनं। परन्तु संस्कृतशब्दः एव सः, सामान्य अर्थे। तत्तु न ज्ञातं यत् लोहितारोहितसमानार्थकौ शब्दौ स्तः इति एव अस्ति। आमान्यः तत् शब्दद्वयमपि समानार्थकमस्ति। अ, अतः तत्र लकार लकारयोः भेदः तावदेव। लकार रकारयोः अर्थः समानः अस्ति। अतः एव पाठभेदः अपि दृश्यते प्रायः लोहित रोहित इति अत्र। एवं खलु? आं महोदय। अग्रिमः शब्दः अस्ति अ, लोहिताश्वः जातः रोहिताश्वः जातः खलु तदनन्तरं अ, कः शब्दः अस्ति अस्माकम् अत्र क्रमे? शिखवत् इति अस्ति। शिखावान्। तदनन्तरम् शिखावान्। आशु शुक्षणी शिखावान् इति पश्यामः अन्यदेकम्। तत्र कथयति पश्यन्तु। शिखाः सन्ति अस्य शिखाशब्दात् तदस्यास्त्यस्मिन् इति मतुप् इत्यनेन मतुप् इति प्रत्ययः भवति। मतुप् इत्यस्य किम् अवशिष्यते? मत् इति अवशिष्यते। शिखा मत्। तदनन्तरं मकारस्य वकारः भवति मादुपदः याश्च मतोर्वोयवादिभ्यः इति सूत्रम् अस्ति शिखावत्। तथा विभक्तिकार्यं कृत्वा शिखावान् इति प्रयोगः भवति। सम्यक्। शिखी इत्यपि पाठः अस्ति व्रीह्यत्वात् व्रीह्यादित्वात् शिखी इत्यपि न पाठः नास्ति परन्तु अस्मिन् अर्थे शिखी इत्यपि उच्यते। तर्हि शिखा शब्दात् अत्र व्रीह्यादिभ्यश्च इत्यनेन इनि प्रत्ययः भवति। शिखा इन् आकारस्य लोपः शिखिन् इति रूपम् अत्र भवति मान्यः। महोदय, शिखी तत्र वह्नि आम् मयूरस्य शिखी अपि अस्ति तस्यापि किल? नाम भवति आम् शिखी तस्यापि अस्ति किल? अत्र पश्यतु। शिखी वह्नौ बलीवर्ते शरे केतुग्रहे द्रुमे मयूरे कुक्कुटे पुंसि शिखावत्यन्यलिङ्गकः। नाम एवं रीत्या एते ते अर्थाः अस्य भवन्ति बलिवर्दः शरः द्रुमः मयूरः कुक्कुटः। एवं रीत्या अन्येपि बहवः अर्थाः भवन्ति तेषु अग्निः इत्यपि अर्थः अस्ति। सम्यक् मन्यः। अस्तु महोदय। आशुशुक्षणिः इति नाम अस्ति अग्रिमम् अग्नेः इत्येव खलु? हा। तर्हि तत्र व्युत्पत्तिः उच्यते आशोष्टुमिच्छति वदति आङ् पूर्वात् शुष्यतेः। नाम आङ् उपसर्गपूर्वकः यः शुष धातुः अस्ति हम्म, शोषणार्थकः शुष धातुः यः अस्ति सन्नन्तात् अनि प्रत्ययः भवति। तर्हि वदामि आङ् धातुः शुष धातुः सन् प्रत्ययः खलु? धातोः कर्मणः समानकर्तृकादिच्छायाम् इत्यनेन सन् प्रत्ययः आ शुष् स संज्ञमः इत्यनेन द्वित्वम् आ शुष् शुष् स तथा आ शु नाम अभ्यासकार्यं भवति आ शु शुष् स लिखन्ति चेत् उत्तमं भवेत्। मूर्धन्यषकारान्तः एषः धातुः का स्थितिः जाता आ शु शुष् स। तदनन्तरम् एकं सूत्रमस्ति षडोः कः सि इत्यनेन धातोः षकारस्य ककारः भवति आशु शुक् स। आदेशप्रत्ययो इत्यनेन सकारस्य षकारः आशु शुक् ष आशुशुक्ष इति जातः।
आशुशुक्ष इति सन्नन्तात् धातोः अङि शुषेः आङि भवेत् एतत् शुषे सनश्छन्दसि अनेन अनि प्रत्ययः जातः आशुक्ष अनि अतो लोपः इत्यनेन सनः अकारस्य लोपः आशुक्ष अनि आशुक्षणि नकारस्य णत्वम् आशुक्षणि सु ऋत्वविसर्ग इत्यादिकं कृत्वा आशुक्षणिः इति रूपं सिद्धं भवति नाम आशोष्टुम् इच्छति यः सः आशोक्षणिः भवति नाम शोषणं कर्तुम् इच्छति अग्नेः स्वभावः तथा किसी भी चीज को सुखा देता है अग्नि या जला देता है या सुखा देता है अतः सः आशु शुक्षणिः भवति इति भावः अनिप्रत्ययः छन्दसि वेदे एव प्रयुज्यते इति न भाषायामपि प्रयुज्यते तदर्थं काचित् युक्तिः प्रदर्शिता अस्ति छान्दसानामपि क्वचित् भाषायां प्रयोगः अध्वर्युकृतनपुंसकमिति ज्ञापकात् एतत् ज्ञापकं भवति एतत् सूत्रम् अत्र ज्ञापकं भवति यत् अनिप्रत्ययः यद्यपि वेदे एव प्रयुज्यते तथापि कुत्रचित् लक्ष्यानुरोधेन लोके अपि प्रयुज्यते एतत् कथं ज्ञापकं भवति तदर्थं तु कौमुद्यां क्रमेण अध्येतव्यं तत्र ज्ञायते इति एकः व्युत्पत्तिप्रकारः अपरः व्युत्पत्तिप्रकारः अस्ति आशु शीघ्रम् आशु शब्दः शीघ्रार्थे प्रयुज्यते आशुं व्रीहिं वा आशु शब्दस्य व्रीहि इत्यपि अर्थः भवति शु क्षणोति आशु शब्द से शीघ्रमपि अर्थः आशु शब्द से व्रीहि इत्यपि अर्थः शु शु इत्यस्य अर्थः भवति उत्तमं सम्यक् प्रकारेण अत्र पश्यन्तु शु इति अव्ययं पूजार्थं भवति तर्हि आशु शु क्षणोति नाम हिनस्ति तत्र क्षणु धातु हिंसार्थे भवति तर्हि आशु शु क्षण इति क्षणधातोः सर्वधातुभ्यः इन् इति उणादिसूत्रेण इन् प्रत्ययः भवति आशु शु क्षण इन् एतस्य इ अवशिष्यते आशु शु क्षणि आशु शुक्षणि तथापि नाम एवं अपरया व्युत्पत्त्यापि एतत् सिद्धं भवति इति भावः आशु शुक्षणिः तर्हि तत्र शुष् इति धातु शोषणे इति अर्थे अस्ति महोदय आम् अपि च क्षणु इति धातु पुंसायम् अस्तु द्वयोः अस्तु रूपं समानमस्ति किल आम् समानम् एतदस्ति अग्रिमः शब्दः हिरण्यरेताः इति खलु हिरण्यरेताः शाकल्यलोपकारणात् विसर्गः न श्रूयते ततः हुतुबुक् ततः दहन ततः व्यवहारः हिरण्यरेताः इत्यस्मिन् विषये किं कथयति हिरण्यं रेतः अस्य इति उच्यते तर्हि हिरण्यम् एतस्य को अर्थः हिरण्यम् एतस्य बहवः अर्थाः भवन्ति तत्र सुवर्णम् इत्यपि अर्थः भवति अयः लौहं कनकं परन्तु सुवर्णमिति प्राधान्येन अत्र अर्थः अवगन्तव्यः रेतः इत्यत्र रेतस् शब्दः भवति तस्यापि बहवः अर्थाः वस्तुतः शुक्रं वीर्यम् इत्यादयः अर्थाः भवन्ति तर्हि हिरण्यं यस्य वीर्यं शुक्रं वर्तते सः हिरण्यरेताः भवति अत्र बहुव्रीहि समासः भवति सान्तः नाम सकारान्तशब्दः एषः हिरण्यरेतस् पुल्लिङ्गे हिरण्यरेताः हिरण्यरेतसौ हिरण्यरेतसः एवं रूपाणि भवन्ति एवमत्र विवेकः करणीयः स्पष्टम् आम् महोदय हुतभुक् हुतं भुङ्क्ते इति हुतभुक् हुतं नाम हुदानादनयोः इति धातोः क्तप्रत्ययः भवति नाम यज्ञे हविः पदार्थरूपेण अस्माभिः यत्किमपि प्रदीयते
अग्निकुण्डौ यत्किमपि स्थाप्यते तत् हुतं भवति। तद् भुङ्क्ते, तस्य भोजनं करोति एषः। अतः हुत भुक्। हुत इति कर्मण्युपपदे भुज धातोः क्विप् प्रत्ययः भवति। क्विप् च अतः तत्र कुत्वादिकं कृत्वा हुत भुक् इति रूपं सिद्धं भवति। हुतभुक् हुतभुग् हुतभुजौ हुतभुजः इत्यादीनि रूपाणि अत्र भवन्ति। क्विपः तु सर्वलोपः भवति, कर्तृर्थे एषः भवति। हुतभुज् इति जकारान्तः एषः शब्दः सिद्धः भवति। एवं खलु स्पष्टम्? आम्। अग्रिमः शब्दः दहनः। दहति इति दहनः। ल्युः अर्थात् नन्दिग्रहिपचादिभ्यो ल्युणिन्या च इत्यनेन सूत्रेण ल्युप् प्रत्ययः भवति। दह ल्यु ल्यु एतस्य यु अवशिष्यते। दह यु तस्य स्थाने अनादेशः भवति। दह अन दहन तथा विभक्तिकार्ये कृते दहनः इति रूपं सिद्धं भवति। स्पष्टम्? आम्। हव्यवाट् इति अस्ति खलु अग्रिमम्? अव्यवाहन इति हाँ, अस्ति। हव्यवाट् में हव्यवाहनः अन्तिमः शब्दः। पश्यामः किमुच्यते। हव्यं वाहयति। वाहयति नाम प्रापयति। ण्यन्तात् वहेः ल्युः। हव्यति उपपदे कर्मण्युपपदे वह धातोः कीदृशः णिजन्तः ल्यु प्रत्ययः भवति। प्रेरणार्थकः णिजेव। नाम स्वयं न वहति, तस्य वहनं कारयति। यजमानाः यज्ञं कुर्वन्ति तत्र तस्य वहनं कारयति, प्रापणं कारयति। अतः हव्य वह णिच् णिच् णित् अस्ति, अतः उपधा वृद्धि भवति। हव्य वाह इ ल्युट् ल्यु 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 एतस्य उ यु अवशिष्यते, अनादेशः। हव्य वाह इ अन णिर्णिटि इलोप हव्यवाह अन हव्यवाहन विभक्तिकार्यं कुर्मः। हव्यवाहनः इति प्रयोगः सिद्धः अत्र भवति। महोदय, कृपया तत् हव्यायोगः ल्यु इति अस्ति, यु अवशिष्यते, अण इति आदेशः भवति। हा, तस्मात् वा कथम् आगच्छति? हा, हव्य आदौ ल्योः अपि पूर्वं णिच् भवति। तत्र वः धातोः णिच् भवति। एवम्, अस्तु। तत्र हेतुमति च इति। हम्म, अस्तु। सः णिच् णित्, अतः उपधः वृद्धिः भवति। हव्यवाह अन हव्यवाहन एवं तत्र सिद्ध्यति। अस्तु। पश्यामि। एवम् अस्ति। हा, यत्तु स्वामी अग्रे खण्डनम् अस्ति, तत्सर्वं सद्यः त्यज्यते। एतावता एकः श्लोकः सम्पन्नः। अद्यतनपाठमादाय प्रश्नाः सन्ति चेत्। महोदय, हव्य इति शब्दः कथं सिद्धः? हाँ सिद्धः? हाँ हव्य शब्दः तदेव नाम द्रविर्वाचकः भवति। हु धातोः यत् प्रत्ययः भवति अचो यत् इत्यनेन। हुदानादनयोः इति धातुः अस्ति खलु, जुहोति इत्यादीनि रूपाणि भवन्ति। जुहोत्यादिगणे इति अस्ति न? आमां हु प्रथमः धातु। धातुः यः अस्ति हु यत् ओ, गुणः हो यत् वान्तो इ प्रत्ययनेन अवादेशः हव्य। हव्य इति प्रयोगः तत्र सिद्ध्यति मन्ये। ओ, अस्तु अस्तु, धन्यवादः महोदय। तथा अस्ति। अस्तु। तर्हि अद्यतनपाठमादाय प्रश्नाः सन्ति वा इतोपि मान्याः? आम् महोदय, हम्म। यथा प्रथम शब्दः अस्ति लोहितश्व महोदय, तत्र पङ्क्तिद्वयं दत्ता महोदय। अहं किञ्चित् विलम्बेन आमां कक्षायाम् कुत्र? अत्र अत्र महोदय। हाम्, अत्र किं कथयति लोहितः अश्वयस्य। अत्र वरुण वरुणस्तु असितानश्वान् कुबेरः कुमुदोपमान्।
हुताशनः किंशुकाभान् वायुर्बभ्रूंस्तथा वृणोत् इति शालिहोत्रात्। हम्म। अस्य को अर्थः महोदय? एकक्षणं रोहितः मृगः अश्ववाहनमस्येति वा? रोहिताश्व अस्य लोहिताः अश्वाः कथं सन्ति इति उक्तम् अस्ति। लोहितवर्णीयाः अश्वाः कथं सन्ति इति शालिहोत्रविधानं वा ग्रन्थः वा तत्र उक्तं वर्तते। नाम वरुणः तु असितान् अश्वान् कुबेरः कुमुदोपमान् द्वितीयान्तमस्ति यत् हुताशनः किंशुकाभान् आयुर्बभ्रूंस्तथा वृणोत्। आम्, नाम यः वरुणः अस्ति खलु सः वरुणः तु असितान् अश्वान्, असितः भवति, सितः भवति श्वेतः, यः श्वेतः न भवति सः असितः भवति। वरुणः असितान् अश्वान्, कुबेरः तु कुमुदोपमान् अश्वान्, हुताशनः अर्थात् अग्निः किंशुकाभान् वा किंशुकाभान् अश्वान् वृणोत् इत्यत्र अस्ति। किंशुकः नाम प्रायः किंशुकाभान् प्रायः रक्तवर्णीयम् इत्येव अर्थः स्यात्, द्रष्टव्यम्। क्षणमेकं पश्यामि। शालिहोत्र इति ईषत् पुस्तकात् स्वीकृतमिति प्रायः महोदय तत्र किंशुक शब्दस्य पलाशविग्रहः किंशुक वदन्तु। शालिहोत्र पुस्तकं खलु? हा हा। पशूनां चिकित्सा कथं कुर्वन्ति इति उक्तवान् न जाने तत् सम्यक् वा इति। कुत्र शालिहोत्रग्रन्थः वा? आम्, सः ग्रन्थः दृष्टः वा भवत्या महोदय? अधुना एव सर्च् कृतवती कुत्र अस्ति इति अस्तु अस्तु, स्यात् स्यात्। नाम तस्मिन् ग्रन्थे एवम् उक्तम् अस्ति, कः कः देवः किं किं वर्णीयम् अश्वम् अवृणोत् नाम स्वीकृतवान्। वरुणः असितवर्णान्, कुबेरः कुमुदोपमान्, हुताशनः किंशुकाभान्। किंशुकाभान् तदेव नाम किंशुक पलाशवृक्षस्य नाम भवति, तस्य पुष्पाणि प्रायः अथवा तस्य वर्णः रक्तवर्णः भवति। अतः तादृशरक्तवर्णीयान् लोहितवर्णीयान् हुताशनः अश्वान् अवृणोत्। वायुदेवः बभ्रून् नाम बभ्रुवर्णीयान् अश्वान् वायुदेवः अवृणोत् इति अस्याः पङ्क्तेः अर्थः अस्ति महोदय। विस्तरेण तु शालिहोत्रग्रन्थः एव अन्वेष्टव्यः अस्ति। अग्रे अपि महोदय रोहितो मृगो अश्व वाहनम्। रोहितः मृगः अश्वः वाहनम् अस्य इति वा, नाम एवं पाठभेदः अपि दृश्यते। रोहितौ अश्वचित्रभानौ हरिश्चंद्र निपात्मजे। नाम रोहितशब्दः तत्र रोहिताश्वचित्रभानौ हरिश्चंद्र निपात्मजे, नाम एतदपि अस्य प्रयोगाः दर्शिताः सन्ति तावदेव। रोहितः रोहितशब्दस्य मृगार्थोऽपि अस्ति, अश्वार्थोऽपि अस्ति, वाहनम् इत्यपि अर्थः अस्ति इति रोहितो मृगोऽश्वो वाहनमस्येति वा इत्यनया पङ्क्त्या उच्यते। एवं खलु? अस्तु महोदय, अग्रिमप्रश्नः अस्ति महोदय, यथा वायुसखा अस्य अत्र बहुव्रीहिसमासः अस्ति महोदय, तेन कारणेन अत्र महोदय टच् इति समासान्त प्रत्ययं न योजितः। हाँ, यतः राजा हस्तकिभ्यः टच् इति तत्पुरुषस्य विषयः भवति। आम् आम् महोदय। हाँ। अतः वायुसखा इति बहुव्रीहिसमास अस्ति चेत् अत्र टच् इति प्रत्ययः न योजितः। अतः अनङ्सौ इति सूत्रेण तत्र कार्यं कृत्वा वायुसखा दीर्घ आकारान्त शब्द सिद्धः। हाँ। नाम स्पष्टः वा प्रश्नः इतोपि वा? दीर्घ आकारान्तः नास्ति एषः, वायुसखी इत्येव अस्ति। अनङादेशेन सिद्ध्यति, तदर्थम् एतत् सूत्रं पश्यतु। अनङ्सौ अनङादेशः क्रियते।
एतस्य रूपसिद्धिः कौमुद्यां काशिकायां वा साध्यते महोदय। न महोदय, मम प्रश्नः अस्ति, मूल शब्द तु श्लोके तु वायुसख इति दत्तं न सखः, महोदय? हा, परन्तु वायुसखा इत्यपि उक्तं चेदपि पाठ न छन्दोभङ्गः न भवति, अतः वायुसखा इत्यपि प्रयोगः भवति। एषः अपि एकः पक्षः अस्ति इति उच्यते। अस्मिन् सन्दर्भे महोदय वायुसखा इति कथं अ, अ, व्युत्पन्ना इति चेत् महोदय, यदि बहुव्रीहि समासः अस्ति तत्र प्रकृतसूत्रं न वर्तते न महोदय, राजाः सखीभ्यः न टश् न न प्रवर्तते। न प्रवर्तते, अतः महोदय तत्र तत्र वायुसखा इत्येव लभ्यते। हाँ, यथा सखी शब्दस्य सखा इति रूपं कथं भवति तद् जानाति भवान्? आं जानाति महोदय। बस वायुसखी शब्दात् वायुसखा इति रूपं भवति, आदेशादिकं कृत्वा सुप्रत्ययं कृत्वा, अस्तु। तावदेव, नूतनः विषयः नास्ति। सखा इति, सखी शब्दात् सखा इति कथं भवति तत् जानाति चेत् वायुसखी इति शब्दात् वायुसखा इति कथं भवति स्वयमेव ज्ञायते। तथा भवति महोदय। समानरीत्या न महोदय? आमामां समानरीत्या। आम्, अस्तु। अग्रे महोदय एक शिखी इति शब्दः अपि अस्ति महोदय, तत्रापि एका पङ्क्तिः दत्ता महोदय, भवान् अपि उक्तवान्। अत्र महोदय आदौ शिखी वह्नो इत्यादि अर्थे। अब हम्म, अग्रिमं पङ्क्ति अस्ति महोदय, मयूरे ते पुंसि शिखावत् अन्यलिङ्गिका हम्म। इत्युक्ते किं मयूरे महोदय? कुक्कुटे पुंसि, मयूरार्थे कुक्कुटार्थे च पुल्लिङ्गे भवति। कः? शिखी शब्दः, शिखी शिखिनौ शिखी शिखिनः। शिखावति अन्यलिङ्गकः नाम शिखावान् यः भवति तस्मिन् अर्थे एषः अन्यलिङ्गकः अपि भवति, अन्यस्मिन् लिङ्गे अपि प्रयुज्यते इति भावः। तर्हि शिखावान् इत्यनेन एतेन कः विवक्षितः इति द्रष्टव्यम्। सप्तमी अस्ति एषा शिखावति अन्यलिङ्गकः। शिखावान् कः भवति? यस्य शिखा भवति, तस्मिन् अर्थे तु एषः अन्यलिङ्गः नाम भिन्नलिङ्गम् अस्य भवति इति वदति। अतः एषा पंक्ति पूर्णतया स्पष्टा न जायमाना अस्ति। शिखावान कः, शिखावती मतलब शिखावान के अर्थ में ये और लिंग से युक्त भी होता है। सामान्यतः शिखा यदि स्त्रियाम् अस्ति तर्हि स्त्रीलिङ्गे अपि भविष्यति, शिखा यदि नपुंसके अस्ति तर्हि नपुंसकलिङ्गे अपि भवति इति अहम् अवगच्छामि। यत्र तु वह्न्यर्थः भवति, बलिवरदार्थः भवति, शरार्थः भवति, केतुग्रहः भवति, ग्रहार्थः भवति, द्रुमार्थः भवति, मयूरः कुक्कुटः च अर्थः भवति, तत्र तु पुल्लिङ्गता एव अस्य। सम्यक्। यत्र एते एते अर्थाः न सन्ति, सामान्यतया शिखावान् कश्चन प्राणी अस्ति। यथा शिखा कस्यचित् महिलायाः अपि भवति, पुरुषस्य अपि भवति, कस्यचित् क्लीबस्य नपुंसकस्यापि स्यात्, तर्हि तत्र अन्यत् लिङ्गमपि विशेषानुसारम् आश्रयितुं शक्यते इति भावः। यथा शिखिनी महिला, शिखि शिखण्डी, शिखण्डी नपुंसकः आसीत् खलु, तद्वत् वक्तुं शक्यते। एवम् अस्य अभिप्रायः स्यात् इति अहं मम बुद्धिः चिन्तयति महोदय। इतोपि विशेषः तु द्रष्टव्यः। अग्रे अपि महोदय एकः अस्ति महोदय, यः द्वितीया व्युत्पत्तिः अस्ति अ, आशु शुक्षिणी इति, तत्र महोदय अ, व्याख्याने लिखिता शु इति पूजा अर्थकः। पूजार्थम् अध्ययः। अत्र महोदय कथं समन्वयः अस्ति महोदय, आशु शु क्षण इन, हम्म। अत्र कोऽर्थः महोदय, आशु शीघ्रं व्रीहि वा शु? पूजा नाम तस्य, पूजा इत्यनेन सम्यक्त्वं गृहीतम् इति चिन्तयामि। नाम झटिति सम्यक्तया च हिंसां करोति, नाम तस्य क्रियायां पूजार्थः गम्यमानः अस्ति। तस्य पूजा तथा उत्तमा अस्ति, सम्यक्तया सः हिंसां करोति इति भावः। पूजा अत्र
अग्नेः पूजार्थे एव शु इति प्रयुक्तः इति अवगन्तव्यम्। शु इति अव्ययमस्ति। इत्युक्ते महोदय शीघ्रं सम्यक्तया च हिंसां करोति इति भावः। हिंसां कुरु कस्य महोदय सम्यक् कस्यापि कस्यापि जिसको जला दिया उसकी हिंसा ही तो करती है अग्नि, और क्या करता है। अस्तु तो पुनः अत्र महोदय पूजार्थ किं किं समन्वयः तदेव तस्य क्रिया या अस्ति सा सम्यक् अस्ति इति। सम्यक्त्वेन पूजार्थम, पूजा नाम सम्माननम। पूजा का अर्थ यहाँ पर केवल वही मत लीजिएगा आपकी जोत जलाई घंटी बजाई वो पूजा होगी, नहीं। पूजा अर्थात सम्माननम। सम्माननम च तस्य अग्नेः तस्य क्रियया गम्यते, नाम सम्यक्तया सः तत्र हिंसां करोति इति। महोदय दहन अपि च हव्यवहान इति शब्दद्वयं साक्षात् तो न पठिता न महोदय नंदी पठितः खलु सूत्रे श्लोके पठितः खलु। न श्लोके तु पठिता किन्तु महोदय यः नन्दी गण अस्ति नन्द्यादि हाँ, गण तत्र आकृतिगण, साक्षात् आकृति। अतः शिष्ट प्रयोगम् अनुसृत्य आम् आम् तत्र स्थापिता। आम्। अस्तु आशोषुटुम् आशोष्टुं महोदय कीदृशं तुमुन् पदमस्ति तुमुन् प्रत्ययान्तं, यथा कर्तुं क्रीडितुम्। अस्तु अत्र अत्र महोदय आ इति यः पदमस्ति अत्र संपूर्ण, उपसर्गत्वेन हाँ संपूर्णार्थे, संपूर्ण रूप से सुखा देता है। एवं। सम्यक् स्पष्टं। तर्हि अन्येषाम् अपि केऽपि प्रश्नाः सन्ति? प्रश्नः नास्ति महोदय। तत्र रोहिताश्वः तत्र वाक्यं दर्शयितुं शक्यते वा? तत्र रोहिताश्वः हरिश्चन्द्रस्य पुत्रः अस्ति। रोहिताश्वः आमां चित्रभानु आमां हरिश्चन्द्र नृपात्मजे इति। अतः तस्य विवरणं दत्तं तावदेव आमां उक्तम्। रोहिताश्व चित्रभानु। हा, हाँ, हरिश्चन्द्र नृपात्मजे इति हाँ, उक्तं किल? रोहिताश्वः एकः तस्य पुत्रः, चित्रभानुः अपरः पुत्रः कस्य? अपरः पुत्रः इति। हरिश्चन्द्रस् इत्याख्यस्य नृपा नृपस्य। अस्तु, समीचीनम्। सम्यक्, सः अर्थः अपि भवत्या स्फोरितः, धन्यवादः। मया इतिहासः न ज्ञायते स्म एषः, अतः तदा अर्थं कर्तुं न शक्तवान्। वस्तुतः अर्थः सरलः एव अस्ति, परन्तु तदा मम बुद्ध्या कार्यं न कृतम्। अतः सम्यक् उत्तमः अर्थः एषः भवत्या उक्तः। उत्तमम्। हा, अन्यत् किमपि मान्यः वक्तव्यं? तर्हि मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणा सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च तत्र अमरकोशः इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे एषः अहं चिन्तयामि 54 पाठः सम्पन्नतां गतः। 55 च श्लोकः पठितः। अग्रिमे पाठे अग्रिमाणि नामानि स्वीकृत्य पुनः पठिष्यामः। तर्हि भवतु शुभरात्रिः, पुनः मिलामः। अद्य भवन्तः अस्मिन् धन्यवादः महोदय। एतं कालं प्रति आगतवन्तः, तदर्थमपि धन्यवादाः। पश्यामः अग्रिमशुक्रवासरे अपि कदाचित्, यत् अत्र कार्यशालायाम् अस्मि अहं 14 दिनाङ्कं यावत्, तदा समयः कदाचित् इतस्ततः भवेत्, परन्तु कक्षाम् अवश्यं करिष्यामि। नमो नमः, शुभरात्रिः।